ओम नमस्ते रुद्रमन्यभवतो धैर्यमे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां मुदरे नमः। यादैशस्य पदमः शिवं बभूवते धनुः शिवादरव्याय तपतया नो रुद्रमृडये। याते रुद्रस्य वादन रघोरापापकाषणे तया नस्तनुभासन्दमय गिरिसन्दाविजागते याविषं गिरिसन्दहस्ते बिभर्षस्तवे शिवाङ्गरत्रदाङ्गर मा एवंसे पुरुषं जगतो शिवेन भजसा त्वा गिरिशाश्च वदामसे। यथा नस्तर्वमित्यगतयक्ष्मकं सुमना असतु पद्यभोजतदिभक्त प्रथमो धैर्योऽभिषको अहेगश्च सर्वान् यम्बयन् सर्वाश्च यातु धान्यः अचो व्यस्ताम्र अरुणवतभ्रश्च मङ्गल एकेनागं रुद्र अभितो दिक्षु शिखास्त्रः सदो वैशाखं हेढयेमहे असव्यावसर्पदे नीलग्रीवो विलोहितः उतैनं गोप अदृशन्नदृशं दधार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेदुषे अथो ये अस्य सत्त्व नोऽहन्तेभ्यो करिर्नमः। प्रमुञ्चदन्वनस्त्वमवयो रात्र्योद्य याश्च ते हस्तैषवपरादावगो भव अवदत्यधनस्त्वधो सहस्राक्षसतेषु ते निषेद्यशल्याणात् मुखाशिवानः सुमना भव विद्यन्तनः कपद्यनो विशल्यो भाणवागं मुद अनेजन्नस्येषव आभुरश्च निषङ्गते याते तरुणे दुष्टभ अस्ते बभूवते धनुः तयास्मान् दुष्टधस्तमयत्वय परिपूज। नमस्ते अश्वायुधाय अनातताय दृष्णवे उपाभ्यां मुदते नमो बाहुभ्यां तवधन्वने परिते जन्मन हेतरस्मान् वृणस्वभिस्तवः अथो य इषुजस्तवारे अस्मिन्निदेहितं। नमस्ते अस्तु भगवान् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। पतये नमो नमः। वृक्षेभ्यो ऋगेभ्यः पशूनां पतये नमो नमः। सस्पञ्जराय त्वये मदे वृद्धीनां पतये नमो नमः। बभ्रुजाय विव्याजेन्नानां पतये नमो नमः। हरिकेशाय भवेदने पृष्ठानां पतये नमो नमः। भवस्य हेत्ये जगतां पतये नमो नमः। रुद्राय तदाविने क्षेत्राणां पतये नमो नमः। शोचाय हन्द्याय वनानां पतये नमो यौषधीनां पतये नमो नमः। पुष्टेर्कोशाय क्रन्दयते वत्तीनां पतये नमो नमः। कृष्णवेदाय तावत् शत्वानां पतये नमो नमः। नमश्चहमानाय व्याधनाव्याधनेन पतये नमो नमः। ककुभाय निषङ्गणे स्तेनानां पतये नमो नमः। निषङ्गण इषुतमते तस्कराणां पतये नमो नमः। वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः। निचैरवे परजराय अरण्याणां पतये नमो नमः। सृकाविभ्यो जगागं दद्भ्यो मृष्णतां पतये नमो नमः। शमद्भ्यो मुक्तञ्जरुभ्यः पवृन्दानां पतये नमो नमः। उष्णेशने गिरिजराय कुलञ्जानां पतये नमो नमः। विषमद्भ्यो दन्वाविभ्यश्च वो नमो नमः। आतन्वानेभ्यः प्रतदानेभ्यश्च वो नमो नमः। आयुस्तद्भ्यो पितृभ्यश्च वो नमो नमः। सद्भ्यो विद्यभ्यश्च वो नमो नमः। स्वपद्भ्यो जागृभ्यश्च वो नमो नमः। तिष्ठद्भ्यो जागृभ्यश्च वो नमो नमः। समाभ्यः समावतिभ्यश्च वो नमो नमः। अश्वेभ्यो अश्वपदेभ्यश्च वो नमो नमः। नमः व्याधनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः। वगनाभ्यस्त्रिगुम्बदेभ्यश्च वो नमो नमः। कृष्णेभ्यो कृष्णपदेभ्यश्च वो नमो नमः। व्रातेभ्यो व्रातपदेभ्यश्च वो नमो नमः। गणेभ्यो गणपतिभ्यश्च वो नमो नमः। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः। रथेभ्यो रथेभ्यश्च वो नमो नमः। रथेभ्यः रथपतिभ्यश्च वो नमो नमः। सेनाभ्यः सेनादिभ्यश्च वो नमो नमः। क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः। सख्यभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः। कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः। इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमः। मृगेभ्यः स्वनेभ्यश्च वो नमो नमः। सभ्यस्वपतिभ्यश्च वो नमो नमः। नमो भवाय रुद्राय नमः सर्वाय पशुपतये नमो नीलग्रीवाय शितिकण्ठाय नमः कवध्यनाय युक्तगेयाय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय परजाय नमो मध्यमाय प्रगल्भाय नमो जगन्याय बुद्धयाय नमः शोभ्याय प्रतिधर्याय नमो याम्याय क्षेम्याय नमः वर्वर्याय कल्याय नमः श्लोक्याय नमः नमः वन्याय कक्षाय नमः स्रवाय प्रतिस्रवाय नमः आशुजेनाय आशुरथाय नमः शूराय ओवन्दधाय नमः वर्मणाय वरोधनाय नमः बिल्वनाय कवचनाय नमः स्रुताय श्रुतसेनाय नमः दन्धभ्याय अनन्याय नमो तृष्णवाय प्रमृदाय नमो धूताय प्रहिताय नमो शङ्करे चेषुतमजाय नमस्तेष्णाय वैजायनाय नमः स्वायाय सुधन्वनाय नमः दुर्गाय रस्याय नमो नाभ्याय वैसन्ताय नमः कोप्याय वाक्याय नमः वश्याय वश्याय नमः मेघ्याय विद्युत्याय नमो इन्द्रियाय जप्याय नमः वाक्याय रेश्म्याय नमः वास्तव्याय वास्तवाय। ॐ हर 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 नमः सोमाय रुद्राय नमस्ताम्राय अरुणाय नमः शङ्घाय पशुपतये नमः उग्राय भीमाय नमो अग्रे वधाय दूरे वधाय नमः हन्द्राय अनेजाय नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवेय मयाभवेय नमः शङ्कराय महेश्वराय नमः शिवाय शिवतनाय नमस्तेत्याय गौर्याय नमः पार्याय वार्याय नमः प्रतरणायोत्तरणाय नमः आचार्याय आराध्याय नमः शत्राय वेण्याय नमस्कृत्याय प्रवाह्याय नमः हिरण्याय प्रवध्याय नमः ककुञ्जराय क्षेणाय नमः कवर्धनाय युक्तगेयाय नमो हृदयाय निर्वेश्वाय नमः पागुंसव्याय रस्याय नमो जिह्वाय हृद्याय नमो रोप्याय रप्याय नमो ऊर्म्याय दोर्म्याय नमः पन्याय पर्णदध्याय नमः वक्रमाणाय विघ्नदाय नमः अक्षरदाय प्रक्षरदाय नमः वक्कलिकेभ्यो देवानागमृदयेभ्यो नमः विक्षेणकेभ्यो नमः विजन्भत्केभ्यो नमः अनुरोहतेभ्यो नमः मेभत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं निरलोहित येषां प्रजानामेषां पशूनां माभेर्मारोम येषां किञ्चनामभुतो ये ते रुद्रस्य वादन शिवा विश्वाह वेषते शिवा रुद्रस्य वेषते तया यमागं रुद्राय तपसेकबद्धने क्षयत्वेर्वाय सुम्नमस्मे देहस्व रक्षाजनो अजितदेव बृह्यराजन शर्मयश्चद्वराः स्तुहेष्टदङ्गत्तदं युवानं मृगन्नपेम उपहत्रमुग्रो मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नवन्तुसेनाः परिणारुद्रस्य हेतरुणद् परित्वे कर्मधरगायो। अवस्थिर मघवद्भ्रस्तमेभ्यस्तोगाय स्तनयाय मृदय मे दुष्टभजवतमशिवानश्चमना भव परमे रक्ष आयन्नदाय कृत्तं वदान आजरविनाकण्डमृदागे विकृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोन्यमस्मन्नो वन्दुजाः सहस्राणि सहस्रदाबाहो स्तवहेदयः तासामेधानो भगवत्परायणामुगाकृतेः सहस्राणि सहस्रतो ये रुद्रा अधिभूम्या तेषां सहस्रयोजने पदम्बानि अस्मिन्महत्यन्नवे अन्तरिक्षे भवाजे नीलग्रीवाजगण्ड सर्वदक्षमाचर नीलग्रीवाजगण्ड दिवगं रुद्रावस्त्रज ये वृक्षे जगत्पिञ्जरा नीलग्रीवा विलोहित ये भूतानामधिपतय विजक्कासक्कवत्तनः ये अन्यायोद्यन्ते पात्रे योजना तेषां सहस्रयोजने वदन्वानजन्मदे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये देवयेषामन्नं वादावलयवस्तेभ्यो दशप्राक्षे दशदक्षर दशप्रदेशे दशाध्याये दशाध्वानमस्तेन मृडयन्तु जयं विष्णु यज्ञनमद्वेष्टे त्वं त्र्यम्बकं मयामहे सुगन्धिं पुष्टिवर्धनो उर्वारु खमिव बन्धनात् मृत्योर्मुक्षेय मामृतादो यो रुद्रोऽग्नो योऽप्सय यवाचरेज यो रुद्राविस्ताभुवनाविवेश तस्मै रुद्राय नमोऽस्तु। ॐ शान्तिः शान्तिः शान्तिः।